अध श्री विष्णु पंचायुध स्तोत्रम् स्फुरत् सहस्रारशिखाति तीव्रम् सुदर्शनम् भास्कर कोडितुल्यम् सुरद्विषाम् प्राणविनाशि विष्णुश्चक्रम् सदाहं शरणं प्रपद्ये। विष्णुर्मुखोद्धानिल पूरितस्य यस्य ध्वनिर्दानव दर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरच्छोणितदिग्धधारां तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनि बाणवर्षी शार्ङ्गं सदाहं शरणं प्रपद्ये। इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि तस्य पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इमं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः। स चक्रशङ्घं स गदाशिशार्ङ्गं पीताम्बरं कौस्तुभवत्सचिह्नम् श्रिया समेतोज्ज्वल शोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये। जले रक्षतु वाराह स्थले रक्षतु वामनः अडव्यां नारसिंहश्च सर्वतः पातु केशवः।
इति श्री विष्णु पंचायुध स्तोत्रम् संपूर्णम्।